चूडामणि कृतभिः वलयीकृतवासुभिः भवोद्भुतभव्याय लीलातरङ्गपण्डितः। इदानीं सिंहावलोकनं द्वितीयभागः किञ्चित् पश्यामः। जातिबाधकाः के के? व्यक्तेः अभेदः, स्वाश्रयव्यक्तेः ऐक्यं। यदि आकाशः आकाशत्वम् इत्युक्ते तत्र आकाशे आकाशत्वं जातिः न भवति, एकः एव तत्र आश्रयत्वं। तत्र व्यक्तेः अभेदः भेदः नास्ति इति कारणात् तत्र तु जातिः कदापि न भवति। तुल्यत्वम् अन्योन अतिरिक्तबुद्धिः, तुल्यसमानबुद्धित्वं। यदा घटं वदामः या कलशं वदामः, घटः कलशः कुम्भः किमपि वदामः, यदि शब्दभेदः तत्र वर्तते किन्तु तत्र पदार्थः एकः एव वर्तते खलु तत्र प्रभुन्तु, अतः घटत्वं कलशत्वं कम्बुग्रीवादिमत्वमेव तत्र स्वीक्रियते। अतः घटत्वजातिः वर्तते, पुनः तत्र कलशत्वजातिः इति अन्यत् न वर्तते इति। शङ्करः परस्पर अत्यन्ताभावसमानाधिकरणयोः एकत्र समावेशः, भूतत्वं मूर्तत्वम् इति। पञ्चभूतेषु भूतत्वं वर्तते। पञ्चभूतेषु इत्युक्ते पृथिव्यप्तेजो वायुराकाशः। मूर्तत्वं पृथिव्यप्तेजो वायु आकाशस्य स्थाने मनः आगच्छति मूर्तत्वे। मनसि मूर्तत्वम् अस्ति, भूतत्वं नास्ति। भूतत्वाभावे मूर्तत्वमपि मनसि तदैव मूर्तत्वाभावे भूतत्वम् आकाशे वर्तते इति कारणात् तत्र शङ्करः भवति। अतः द्वयोर्मध्ये भूतत्वे मूर्तत्वयोः द्वयोरपि जातिः न भवति। तदेव शरीरत्वम् इन्द्रियत्वमपि स्वीकर्तुं शक्यते। अनवस्थितिः इत्युक्ते क्लुप्तसजातीयवस्तुषु अप्रामाणिककल्पना समाप्त्यभावः इत्युक्ते किं भवति? क्लुप्तवस्तुसजातीयवस्तुषु परम्पराकल्पना अनवस्था। यदा द्रव्यत्वजातिः वदामः, पुनः तत्र द्रव्यत्वजातिः, पुनः तत्र जातिः द्रव्यत्वजातिः इति कल्पना भवेत्, तदा तेषु तु जातिः न वर्तते, तावत् न करणीयम् इति कारणात्। रूपहानिः इत्युक्ते सामान्यभिन्नः विशेषः भवति। परमाणुषु अपि विशेषः वर्तते इत्येतत्, तत् सामान्यभिन्नः तत्र विशेषत्वं वर्तते। यदि तत्र जातिस्वीकारः अस्माभिः क्रियते चेत् किं भवति? स्वरूपस्यैव तत्र हानिः भवेत्। अत एव तत्रापि जातिः न भवति। तदेव असम्बन्धः इति। असम्बन्धः प्रतियोगिता अनियोगिता अन्यतरसम्बन्धेन समवाय अभावः। असम्बन्धः समवाय अभावयोः जातिमध्ये बाधकः भवति। द्रव्यजातिः समवायसम्बन्धेन वर्तते, तदेव यदि समवायत्वजातिः वदामः तदा समवायत्वस्य समवायसम्बन्धेनैव स्थितिः भवेत्, ततः न भवेत्। अतः समवायेपि जातिः तदा न भवति इत्येव वक्तव्यम् अस्ति। अभावविभागः संसर्गाभावः अन्योन्याभावः इति द्विविधम् उक्तं तत्र मुक्तावल्यां। संसर्गाभावे प्रागभावः प्रध्वंसाभावः अत्यन्ताभावः इत्युक्तं। घटः भविष्यति, इदानीं घटः भविष्यति इति प्रागभावः भवति, घटो नष्टः इति ध्वंसः भवति, घटः नास्ति इति अत्यन्ताभावः भवति। विनाशे अभावत्वं प्रागभावस्य लक्षणं, जन्य अभावत्वं प्रध्वंसाभावस्य लक्षणं, नित्यसंसर्गाभावत्वम् अत्यन्ताभावस्य लक्षणम्। अत्र अभावत्वम् इत्युक्ते भावभिन्नत्वम् इति उच्यते। अन्योन्याभावः इत्युक्ते घटो न पटः इति। न पदेन भेदः तत्र स्वीक्रियते। इदानीं कारणविभागः, समवायिकारणम् असमवायिकारणं निमित्तकारणम् इति त्रिविधं कारणम् उक्तमस्ति। तदा समवायिकारणं समवायसम्बन्धेन कार्यवत्तं, समवायत्वं नित्यसम्बन्धत्वं, नित्यसम्बन्धत्वे सति इति स्वीकरणीयं भवति। तन्त्वादौ समवायसम्बन्धेन सत् पटं यः उत्पादयति तत् समवायिकारणं भवति। समवायिकारणं सर्वदा द्रव्यमात्रवृत्तिः, द्रव्येष्वेव वर्तते। समवायकारणम् अवयवयोः मध्ये समवायसम्बन्धः, जातिव्यक्त्योः मध्ये समवायसम्बन्धः वर्तते, गुणगुणिनोः मध्ये समवायसम्बन्धः वर्तते, क्रियावतोः मध्ये तदा नित्यद्रव्यविशेषयोः मध्ये च समवायसम्बन्धः वर्तते। कारणत्वेन अत्र सम्बन्धः उच्यते। असमवायिकारणं गुणकर्म मात्रवृत्तिः, द्रव्यमात्रवृत्तिः समवायिकारणं भवति।
असमवायिकारणं सर्वदा गुणकर्म उभय गुणेषु कर्मसु एव वर्तते, अन्यत्र न भवति असमवायिकारणं। स्वसमवायिसमवेतत्वसम्बन्धेन वृत्ति तावत् तन्तुं प्रति तन्तुसंयोगः तन्तुरूपं पटरूपं। यदि तन्तुसंयोगः तन्तुं प्रति कारणं भवति तदेव तन्तुरूपं पटरूपं प्रति कारणं भवति। कार्यैकार्थप्रत्यासक्तिः इति कारणे एव एकप्रत्यासक्तिः इति द्विविधं भवति असमवायिकारणं। निमित्तकारणं समवायि असमवायिकारणयोः भिन्नं भवति निमित्तकारणं। कारणम् इत्युक्ते अन्यथा सिद्धिशून्यत्वे सति नेतकार्यपूर्ववृत्तित्वमेव कारणम् इति स्वीक्रियते। अन्यथा सिद्धिः इत्युक्तं खलु। अन्यथा सिद्धिः इत्युक्ते किं भवति? घटकार्यं प्रति अन्यथा सिद्धिः पञ्चविधम् उक्तं। येन सह पूर्वभावः दण्डत्वं स्वीक्रियते। येन सह इत्युक्ते दण्डत्वादिकधर्मेण सह दण्डः वर्तते खलु घटकार्ये, तत्र दण्डस्य धर्मः इति दण्डत्वं स्वीक्रियते चेत् दण्डत्वादिकधर्मेण सह दण्डात्मककारणस्य दण्डस्य कारणत्वं दण्डत्वेव वर्तते, किन्तु दण्डत्वे तत् पूर्ववृत्तिता तत्रापि घटकार्यपूर्ववृत्तिता दण्डत्वे अपि वर्तते, किन्तु तद्धर्मत्वं दण्डत्वं तु घटकार्ये अन्यथा सिद्धमेव भवति। कारणम् आदाय वा एष्य दण्डरूपं, दण्डरूपस्य दण्डकारणम् आदाय दण्डरूपसत्त्वे घटसत्त्वं दण्डरूपाभावे घटरूपाभावः इति अन्वयव्यतिरेकौ गृह्येते तद्रूपम् अन्यथा सिद्धं। दण्डरूपस्य दण्डकारणम् इत्युक्ते दण्डः घटं प्रति कारणं खलु, तदा दण्डरूपसत्त्वे घटसत्त्वम् इति वदामः। दण्डरूपाभावे घटाभावः इति वक्तुं शक्यते वा इत्युक्ते रूपसत्त्वे दण्डः रूपसत्त्वे दण्डः वर्तते, रूपाभावे दण्डाभावः वर्तते, किन्तु तत् स्वीकृत्य अत्र दण्डरूपसत्त्वे घटसत्त्वं दण्डरूपाभावे घटरूपाभावम् इति वक्तुं न शक्यते। अतः एव अन्वयव्यतिरेको यत्र गृह्येते तद्रूपं तावद्रूपमेव तत्र अन्यथा सिद्धं भवति। तृतीयं भवति अन्यं प्रति पूर्वभावे ज्ञाते यत् पूर्वभावविज्ञानम्। आकाशं किं भवति? शब्दात्मककार्यं प्रति आकाशपूर्ववृत्तित्वे ज्ञाते, घटकार्यं प्रति आकाशपूर्ववृत्तित्वं ज्ञायते। यदि शब्दात्मककार्यं प्रति आकाश इत्युक्ते शब्दात्मककार्यं प्रति एव आकाशस्य पूर्ववृत्तित्वं तत्र प्रथमं गृह्यते। तदनन्तरं यदि घटपूर्ववृत्तित्वमपि आकाशस्य स्वीक्रियते चेत् तादृशः द्वितीयस्वीकृतः आकाशः तत्र अन्यथा सिद्धः भवति। आकाशस्य शब्दं प्रति जनकत्वे अवच्छेदं किं भवति? खवत्वं वा कवत्वं वा घवत्वं वा इत्युक्ते विनिगमनाविरहात् विशेषपदार्थो वा इत्युक्तं विशेषपदार्थः वा एव तत्र अवच्छेदनं भवति। तदा जनकं प्रति पूर्ववृत्तिताम् अपरिज्ञाय न गृह्यते इति कुलालपितम्। यदि कुलालपितुः घटजनकं कुलालं प्रति घटजनकः कुलालः घटजनकस्य प्रतिजनकः कुलालपिता भवति, तदा कुलालस्य पूर्ववृत्तिता कुलालपितुः अस्ति इति कारणात् घटे तस्य कारणत्वं स्वीक्रियते वा इति चेत् न, कुलालपितुः अन्यथा सिद्धः एव भवति। अतिरिक्तम् अथापि यद्भवेत् नेतावश्यकपूर्वभाविनः इत्युक्ते यद्यत् कारणम् अवश्यक्लुप्तनेतपूर्ववर्ति दण्डादिभे कारणम् आवश्यकं भवति। क्लुप्तनेतक्लुप्तं व्यापकत्वमपि तत्र वर्तते, नेतक्लुप्तत्वमपि तत्र वर्तते। तद् कार्यसम्भवे अवश्यक्लुप्तनेतपूर्ववर्ति दण्डादिभ्यः एव कार्यसम्भवे रासभाविकं तत्र मृत् आनीतं खलु। मृत् आनीतम् इति कारणात् तत्र पूर्ववर्तित्वमपि वर्तते इति कारणात् रासभस्य तस्य कारणतः न स्वीक्रियते। रासभेन मृत् आनीतमेव। यदि रासभेन मृत् न आनीतं येन केनापि आनीतं तदापि घटः भविष्यत्येव। अतः रासभः अत्र अन्यथा। नव्यासु किं वदन्ति? लघुनेतपूर्ववर्तिनः एव कार्यसम्भवे यदा क्लुप्तवृत्तिनः कार्यव्यापकस्य कारणस्य दण्डादेः अतिरिक्तं रासबाधकं तत्त्वम् अन्यथा सिद्धं। यदि कार्यकृतनेतलघुवृत्तित्वावेव कार्यसम्भवे अनेनैव पञ्चम अन्यथा सिद्धेरेव अवश्यकृतनेतपूर्ववृत्तित्वम् इति वदामः चेदेव कार्यसम्भवे त्रिधा। दीपिकायां तु तत्र त्रिधा उक्तं, मुक्तावल्यां तु पञ्चधा उक्तम्। एतत् सर्वं तु शिष्यबुद्धिवैसद्ध्यार्थमेव। केवलम् अवश्यकृतनेतपूर्ववृत्तित्वमेव तत्र अपेक्षते कार्यसम्भवे, तदन्यत् सर्वम् अन्यथा सिद्धं भवति इति उच्यते।
नमस्कारः, धन्यवादाः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।